प्रथमः प्रश्नः अस्ति आगमनविधेः प्रयोगः भवति। आगमनविधि जानन्ति सर्वे, व्याकरणशिक्षणे एव प्रयोगः भवति। अत्र विकल्पाः सन्ति भाषाशिक्षणे, इतिहासशिक्षणे, व्याकरणशिक्षणे, काव्यशिक्षणे। ये उत्तरं जानन्ति कमेण्ट् बाक्स् मध्ये लिखन्तु। अत्यन्तः सरलः प्रश्नः अस्ति। आगमनविधेः प्रयोगः भवति व्याकरणशिक्षणे, जानीमः वयम्। आगमनविधेः सोपानानि अपि वदामि। प्रारम्भिकसमये अस्ति उदाहरणम्, अनन्तरं निरीक्षणम्, अनन्तरं नियमनिर्धारणम्, अन्ते अस्ति मूल्याङ्कनम्। एते चत्वारि सोपानानि सन्ति। आगमनविधि अर्थात् आरोहपद्धति इति। आगमनविधेः पर्यायवाच्यशब्दः भवति आरोहपद्धति। इतोपि एकं पर्यायवाच्यशब्दः अस्ति मनोविज्ञानिपद्धति इति वदन्ति केचन, पुनश्च आविष्कारविधि इति अपि केचन वदन्ति। तर्हि आरम्भं कुर्मः। एतत् ज्ञातवन्तः एव। अत्र सम्यक् उत्तरं भवति व्याकरणशिक्षणम् इति। व्याकरणशिक्षणे एव आगमनपद्धति अथवा आरोहपद्धत्याः प्रयोगः भवति। एतस्य बहूनां पर्यायवाच्यशब्दनामानि सन्ति, यथा आगमनविधि, आरोहपद्धति, आविष्कारपद्धति, मनोविज्ञानिपद्धति। एतावत् चतस्रः नामाः एव अत्र वर्तन्ते। केचन उक्तवन्तः परीक्षा प्रश्नानामपि क्रम इति स्थापयन्तु, अतः अद्य वयं क्रमः अपि स्थापितवन्तः। पुनश्च यदि कस्यचित् किमपि शङ्का अस्ति चेत्, यथा कस्मिंश्चित् प्रश्ने यदि संशयः अस्ति चेत् भवन्तः कमेण्ट् बाक्स् मध्ये तत् प्रश्नं लिखन्तु। लैव् चाट् मध्ये न, कमेण्ट् बाक्स् मध्ये एव तत् प्रश्नं लिखन्तु। तत् प्रश्नं वयम् अवश्यं परश्वः आनयामः। यत्किमपि भवतः संस्कृतशिक्षणसम्बन्धीय एव संशयः अस्ति अथवा व्याकरणसम्बन्धीय संशयः अस्ति CBT परीक्षानुगुणं, तत् प्रश्नं भवन्तः कमेण्ट् बाक्स् मध्ये स्थापयन्तु। वयम् अवश्यं परश्वः अर्थात् 29 दिनाङ्के कमेण्ट् मध्ये ये केऽपि प्रश्नाः सन्ति तान् प्रश्नान् अवश्यम् आनयामः। एतावत् लक्ष्यमस्ति एव। अन्यथा भवन्तः अपि दूरवाणीं कृत्वा अपि प्रष्टुम् अर्हन्ति। दूरभाषक्रमाङ्कः डिस्क्रिप्शन् मध्ये अस्ति। अग्रिमः प्रश्नः मूल्याङ्कनं कतिविधं? मूल्याङ्कनसन्दर्भात् अस्ति। अत्यन्तः सरलः प्रश्नः। त्रिविधम्, एकविधं, द्विविधं, चतुर्विधम्। उत्तराणि ये जानन्ति ते कमेण्ट् बाक्स् मध्ये लिखितुम् अर्हन्ति। मूल्याङ्कनं यद् अस्ति तद् द्विविधं भवति। आन्तरिकमूल्याङ्कनं, बहिर्मूल्याङ्कनम्। एतावत् मूल्याङ्कनं द्विविधमेव वर्तते। अग्रिमः प्रश्नः परम्परागतसहायक उपकरणम् अस्ति। अर्थात् अस्माकं शिक्षणक्षेत्रे एकम् उपकरणम् अस्ति यत् परम्परागतं। पूर्वं प्राचीनकाले अपि तस्य प्रचलनम् आसीत्, इदानीम् अपि तस्य प्रचलनं भवति। तद् किं? दूरदर्शनं, श्यामपट्टः, मानचित्रम्, आकाशवाणी। दूरदर्शनं तु एव इदानीन्तन एव प्रायः शिक्षाक्षेत्रे इदानीमेव दूरदर्शनस्य प्रयोगं कुर्वन्ति। श्यामपट्टः अर्थात् ब्लाक्बोर्ड् भवति। अत्र इदानीं तु ब्लाक्बोर्ड् इत्यस्य प्रयोगः तथा न भवति। इदानीं ग्रीन् बोर्ड् व्यवहारं भवति, वैट् बोर्ड् व्यवहारः भवति। तथापि पट्टः इति वक्तुं शक्नुमः। मानचित्रम्, आकाशवाणी। अत्र सम्यक् उत्तरं वयं वक्तुं शक्नुमः श्यामपट्टः। श्यामपट्टः एव परम्परागतसहायक उपकरणमेव अस्ति। अग्रिमः प्रश्नः स्वविचारान् बोधगम्यान् कर्तुं शिक्षकः किं करोति? स्वस्य विचारान् छात्रान् बोधयितुं शिक्षकः किं करोति? विभिन्नाः प्रश्नान् पृच्छेत्, उदाहरणदृष्टान्तादि अनुसरेत्, अग्रे अस्ति वरिष्ठछात्रैः वाचयेत्, कठिनशब्दान् अवलम्ब्य पाठयेत्। अर्थात् स्वविचारान् बोधगम्यम् अर्थात् बोधयितुं शिक्षकः किं करोति? शिक्षकस्य का प्रचेष्टा भवति? अत्र समुचितम् उत्तरं भवति स्वविचारान् बोधगम्यं कर्तुं शिक्षकः उदाहरणदृष्टान्ति आदिकम् अनुसरेत्। उदाहरणं, दृष्टान्त इत्यादि तत्र संस्थाप्य एव अग्रे चलति, अग्रे कार्यं करोति। अर्थात् उदाहरणद्वारा एव छात्राणां समस्यायाः समाधानं भवति। प्रत्यक्ष उदाहरणं द्वारा अपि छात्राणाम् अनुक्षणमेव बोधनं भवति। अतः शिक्षकः स्वविचारम् अर्थात् यत्किमपि शिक्षकः विचिन्त्य आगतवान् तत्सर्वं छात्रान् बोधयितुम् उदाहरण अन्यथा दृष्टान्तादीनामेव उदाहरणं ददाति। यथा स्वच्छभारतविषये शिक्षकः पाठयेत्, तदा शिक्षकः किं करोति नाम ये कर्मचारिणः सन्ति, स्वच्छकर्मचारिणः, तेषाम् उदाहरणं दत्वा सः दर्शयति एते कर्मचारिणः अस्माकं परिवेशं स्वच्छतां कुर्वन्ति इति। अतः दृष्टान्त अथवा उदाहरणद्वारा एव शिक्षकः प्रत्येकं विचारं छात्राणां बोधगम्यं कारयति। अग्रिमः प्रश्नः छात्रहितसम्पादने कस्य अधिकं महत्त्वम् अस्ति? छात्रस्य हिताय कस्य महत्त्वम् अधिकम् अस्ति? विद्यालयस्य, पाठ्यपुस्तकस्य, योग्यशिक्षकस्य, धनिकस्य? छात्राणां हितं सम्पादनाय
शिक्षकस्य महत्त्वं सर्वदा अधिकं भवति। विद्यालये तु सर्वत्र भवति, किन्तु प्रत्येकस्मात् विद्यालयात् प्रत्येकविद्यालयात् उत्तमाः छात्राः न समागच्छन्ति। तथैव पाठ्यपुस्तकानि अपि समानाः भवन्ति, किन्तु छात्राः ये सन्ति ते भिन्नभिन्न सन्ति। अतः यदि कश्चन योग्यशिक्षकः भवति तर्हि सः किं करोति, छात्राणां हितसम्पादनाय अधिकं महत्त्वं प्रदानं करोति, अधिकमपि प्रचेष्टां करोति छात्राणां हिताय। अग्रिमप्रश्नं प्रति गच्छामः। विचारसम्प्रेषणे प्रमुख उपायः अस्ति। विचारसम्प्रेषणे अर्थात् शब्दस्य अर्थं जानीमः किञ्चित् सामान्यरूपेण। विचार अर्थात् चिन्तनं, सम्प्रेषणम् अर्थात् अग्रे प्रेषणं। सम्प्रेषणम् इति शब्दस्य अर्थं शब्दः बहुवारम् आगच्छति, अतः अर्थमपि भवन्तः सर्वे जानन्तु। सम्प्रेषणम् अर्थात् अग्रे प्रेषणं। स्वस्य विचारं कथं वयं छात्रान् प्रति दातुं शक्नुमः। दृश्यश्रव्य उपकरणद्वारा, पुस्तकद्वारा, उच्चैः उक्त्वा अथवा मधुरसरलभाषाद्वारा। नास्ति अत्र संशयः, वयम् अस्माकं चिन्तनानि कथं सम्प्रेषणं कर्तुं शक्नुमः। मधुरा सरला यदि अस्माकं भाषा अस्ति तर्हि छात्राः अस्माकं वाणीं सर्वदा शृण्वन्ति। यदि वयं दृश्यश्रव्य उपकरणानां प्रयोगं कुर्मः तर्हि तत्र वयम् अस्माकं चिन्तनं संस्थापयितुं न शक्नुमः, किन्तु यदि सरला मधुरा भाषा अस्माकम् अस्ति तर्हि वयम् अस्माकं चिन्तनम् अग्रे अपि प्रेषयितुं समर्थाः भवामः। कक्षायाम् अध्यापनसमये शिक्षकः कुत्र अवधानं दद्युः। यदा शिक्षकः कक्षायां पाठयति तस्मिन् काले शिक्षकस्य दृष्टिः कुत्र भवेत्, विषयेषु, स्वकार्येषु, मन्दबुद्धिछात्रेषु, सर्वेषु अपि छात्रेषु। संशयः नास्ति एव अत्र। यदा वयं पाठयामः तदा अस्माकं लक्ष्यं सर्वेषु छात्रेषु अपि भवेत्। अन्यथा यदि छात्राणां कृते यदि केवलं वयं ध्यानं दद्मः, तत्र ये उत्तमाः छात्राः सन्ति ते किं भवन्ति, ज्यामिताः भवन्ति, ते पठितुं न इच्छन्ति। अतः अस्माकं लक्ष्यं दृष्टि सर्वेषु छात्रेषु भवेत् एव। छात्रः कं गुणं वीक्ष्य अध्यापकं सम्मानयति। छात्रः शिक्षकस्य कं गुणं पश्यति, कं गुणं पश्य सः तं सम्मानं प्रदानं करोति। अर्थात् शिक्षकस्य कीदृशः गुणः भवेत् येन छात्रः तं सम्मानं दास्यति। समयपालनं, समयानुवर्तितः शिक्षकस्य कश्चन अत्यन्तं महत्त्वपूर्णः गुणः अस्ति, तत् समयानुवर्तितः भवेत् एव। निष्पक्षव्यवहारः अर्थात् सर्वैः छात्रैः सह समानरूपेण व्यवहारः कर्तव्यः। अन्यथा कश्चन उत्तमः बालकः अस्ति तेन सह उत्तमः व्यवहारः, अन्यथा कश्चन परिचितः अस्ति तेन सह उत्तमः व्यवहारः, कश्चन अपरिचितः अस्ति अन्यथा कश्चन मन्दबुद्धिबालकः अस्ति तेन सह सम्यक् रूपेण न व्यवहारः। एतत् निष्पक्षः अर्थात् सर्वैः छात्रैः सह समानरूपेण व्यवहारः। कर्तनिष्ठा अत्र नास्ति, कर्तव्यनिष्ठा इति भवति। कर्तव्यनिष्ठः अर्थात् शिक्षकः स्वकर्तव्यान् अपि पालनं करोति, अथवा सर्वदा क्रीडार्थं यः प्रेषयति। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। शिक्षकः सर्वदा कर्तव्यनिष्ठः स्यात्। शिक्षकस्य यत्किमपि कर्तव्याः सन्ति तस्य अनुपालनं करणीयं। यथा समयस्य पालनं, निष्पक्षव्यवहारः भवेत्, पुनश्च सम्यक् रूपेण पाठयति चेत् छात्राः तम् अनुसरणं कुर्वन्ति, सम्मानमपि प्रयच्छन्ति। कक्षायां समीचीनं वातावरणं कदा निर्मितः भवति। कक्षायां कदा किं भवति, उत्तमः वातावरणस्य निर्माणं भवति। यदा छात्रः शिक्षकेभ्यः बिभेति, यदा शिक्षकः सम्यक् पाठयन्ति, यदा छात्राः शान्ताः भवन्ति, यदा छात्राः स्वतन्त्राः भवन्ति। उत्तरं ये जानन्ति वक्तुं शक्नुवन्ति, यतोहि एषः प्रश्नः पूर्वमेव अहम् उपस्थापितवान् आसम्। यदा कक्षायाः सम्यक् शिक्षकः पाठयति, सम्यक् रूपेण यदा शिक्षकः पाठयति कक्षायां, तदा अस्माकं कक्षायाः वातावरणं सम्यक् भवति। यदि शिक्षकः तत्र छात्रान् भयं प्रदर्शयिष्यति तदा छात्राः पठने रुचिं न प्रदर्शयिष्यन्ति। शान्तः कदा भवति, यदा शिक्षकः सम्यक् रूपेण न पाठयति तदा छात्राः शान्ताः भवन्ति, शयनं कुर्वन्ति। अतः यदा शिक्षकः सम्यक् रूपेण पाठयति तदा एव कक्षा सम्यक् रूपेण एव चलति। अध्यापकः कीदृशः भवेत्। अध्यापकः कीदृशः भवेत्। अध्यापकः सर्वदा ज्ञानवान् भवेत्। अध्यापकः राजनीतिज्ञः अथवा स्वार्थसम्पादकः अथवा सामान्य कर्मचारी भवति चेत् छात्राणां लाभः न भवति। अतः अध्यापकः सर्वदा ज्ञानवान् एव भवेत्। अग्रिमप्रश्नः, शिक्षायाः मुख्यं कार्यं किम्। अस्माकं शिक्षायाः मुख्यं कार्यं किम् अस्ति। उपाधिप्रदानम्, अग्रिमकक्षाप्रवेशः, चरित्रनिर्माणं, न किमपि।
एतत् प्रश्नम् एषः प्रश्नः अपि पूर्वमेव अहम् उपस्थापितवान् आसम्। अतः प्रश्नः अपि सरलः अस्ति, उत्तरमपि अत्यन्तं सरलः अस्ति एव। शिक्षायाः मुख्य उद्देश्यमस्ति छात्रः चरित्रवान् भवेत्। उपाधिप्रदान अर्थात् डिग्री प्रदानेन लाभः नास्ति। इदानीं बहवः छात्राः सन्ति येषां सविधे डिग्री अस्ति एव, अग्रिमकक्षां प्रति प्रवेश तदपि लक्ष्यं नास्ति। छात्रः चरित्रवान् भवेत्, ज्ञानवान् भवेत्, तदेव शिक्षकस्य अथवा परिवारजनानामेव लक्ष्यं भवति। शिक्षायाः प्रमुख अङ्गः किम्? अस्माकं शिक्षायाः प्रमुख अङ्गः किम् अस्ति? सरलः प्रश्नः एव, उत्तराणि सर्वे दातुं शक्नुवन्ति। पाठ्यक्रमः, धनं, विद्यार्थी, विद्यालयः। शिक्षायाः प्रमुखम् उद्देश्यं भवति, प्रमुख अङ्गः भवति पाठ्यक्रमः। यतोहि पाठ्यक्रमेण विना वयं किमपि न कर्तुं शक्नुमः। यत् परम्परागतं पश्यन्तु, परम्परागते विद्यालयः आसीत्, विद्यार्थिनः सन्ति, विद्यालयः अस्ति, किन्तु तत्र किं पाठनीयं यदि निर्धारितं नास्ति चेत् समस्या। हाँ, पाठ्यक्रमः अस्ति, अर्थात् पाठ्यक्रमः कान् दृष्ट्वा भवति? तत् छात्रान् दृष्ट्वा पाठ्यक्रमं भवति। अतः शिक्षायाः प्रमुख अङ्गः भवति पाठ्यक्रमः। पाठ्यक्रमेण विना वयं किमपि कर्तुं न शक्नुमः। अग्रिमः प्रश्नः, सः आदर्शशिक्षकः भवितुं सम्भवति यस्य धनमस्ति, शिक्षणे रुचिः अस्ति, उपाधयः सन्ति अथवा प्रतिष्ठा सन्ति। उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये अपि लिखन्तु। यः आदर्शशिक्षकः भवितुं सम्भवति अथवा कः आदर्शशिक्षकः भवितुं सम्भवति? यस्य शिक्षणे रुचिः अस्ति, यस्य पाठने रुचिः अस्ति, सः एव आदर्शशिक्षकः भवितुम् अर्हति। समाजे एतादृशाः बहवः इदानीं सन्ति ये केवलं पाठयन्ति, तेषां पाठने लक्ष्यं नास्ति, तेषां चिन्तनं नास्ति, कथं पाठनीयं, किं पाठनीयं, कौशलानां विषये अपि ज्ञानं नास्ति। अतः ते शिक्षकः ते धनोपार्जनाय केवलं पाठयन्ति, किन्तु सः आदर्शशिक्षकः भवितुम् अर्हति यस्य शिक्षणे केवलं रुचिः अस्ति। अग्रिमः प्रश्नः, अनुशासनहीनतायाः कारणानि कानि सन्ति? अनुशासनस्य हीनतायाः कारणं किं भवेत्? दूषिताः सामाजिकव्यवस्था, दूषिताः शिक्षापद्धतिः, हीना आर्थिकदशा, एतानि सर्वाणि। सम्यक् उत्तरम् अत्र भवति एतानि सर्वाणि। अनुशासनस्य अभावः कुत्र भवति? यदि सामाजिक सम्यक् नास्ति, यदि कश्चन बालः असामाजिक स्थितिषु यदि जन्मं नयति, असामाजिकक्षेत्रेषु यदि जन्मं नयति, तर्हि तस्य सविधे कदापि अनुशासनं न आगच्छति। दूषिता शिक्षापद्धतिः यदि अस्ति, यदि तत्रापि विद्यालये अपि सम्यक् नास्ति, शिक्षकाः अपि सम्यक् समये न आगच्छन्ति, सम्यक् रूपेण न पाठयन्ति, तत्रापि शिक्षापद्धतिः अपि यदि सम्यक् नास्ति, तत्रापि छात्रः अनुशासनस्य विषये ज्ञानं न प्राप्नोति। अर्थात् समाजतः छात्रः विद्यालयं प्रति गच्छति, अतः समाजे यदि सः ज्ञानं न प्राप्नोति तर्हि विद्यालयात् अपि यदि ज्ञानं न प्राप्नोति तर्हि कथं सः अनुशासनस्य महत्त्वं ज्ञास्यति? आर्थिकदशा, यदि आर्थिकदशा अपि सम्यक् नास्ति चेत् तत्रापि अनुशासनस्य प्रभावः भवति। अतः एतानि सर्वाणि एव अनुशासनस्य कारणानि भवन्ति। यस्य सविधे धनं नास्ति, सः बहु कष्टेन जीवति, सः विकल्पं सर्वदा पश्यति। अतः एतानि सर्वाणि एव अनुशासनहीनतायाः कारणानि भवन्ति। पञ्चदशप्रश्नः, शिक्षणे वस्तुनिष्ठपरीक्षणस्य मूल्याङ्कनं सरलं भवति इति सिद्धान्तः कथं रोचते? मूल्याङ्कनसन्दर्भात् एव अस्ति, परीक्षणमूल्याङ्कनसन्दर्भात्। वस्तुनिष्ठप्रश्नाः यदि भवन्ति चेत् अस्माकं कृते परीक्षणाय सरलं भवति अथवा मूल्याङ्कनाय सरलं भवति। सत्यम् असत्यं, क्षम्यताम्, असत्यं सत्यम्, अव्याप्तम् अपर्याप्तम्। उत्तराणि तु जानन्ति एव सर्वे। वस्तुनिष्ठपरीक्षाद्वारा अस्माकं मूल्याङ्कनं सरलं भवति। केवलं वयम् उत्तरान् दृष्ट्वा एव चयनं कृत्वा एव अङ्कान् दातुं शक्नुमः। अतः इदानीं किं भवति, वस्तुनिष्ठपरीक्षायाः सर्वदा भवति चयनपरीक्षासु, यथा CBT भवतु, OSSTT भवतु, यत्र केवलं चयनात्मकपरीक्षासु चयनात्मक उत्तराणि तत्र भवन्ति। अतः शिक्षणे वस्तुनिष्ठपरीक्षणस्य मूल्याङ्कनं सरलं भवति इति सिद्धान्तः सत्यमेव। अग्रिमः प्रश्नः अस्ति, यदि कक्षायां कश्चित् छात्रः उत्तरं वक्तुं समर्थः न भवति तदा अध्यापकः किं कुर्यात्? अत्यन्तः सरलः प्रश्नः। पूर्वमेव एषः प्रश्नः अहं पृष्टवान् आसम्। यदि कक्षायां कश्चित् छात्रः उत्तरं वक्तुं समर्थः न भवति तदा अध्यापकः किं करोति? यत्र भवन्तः उत्तरं दातुं शक्नुवन्ति। विकल्पाः सन्ति, स्वयम् उत्तरेत्, अथवा छात्रस्य शारीरिकदण्डं स्यात्, छात्रस्य अनुत्तरकारणं ज्ञातुं यतेत्, प्रयासरतं कुर्युत्, अन्यान् छात्रान् उत्तरयितुम् आदिशेत्। अत्र
काचित् अत्र सामान्यरूपे दोषाः सन्ति, यथा उत्तरयितुम् अत्र सामान्यचित् कुत्रचित् अशुद्धाः सन्ति। हा, अत्र सम्यक् उत्तरं भवति यदि छात्रः उत्तराणि वक्तुं न समर्थः भवति, तस्य अनुत्तरस्य उत्तर न प्रदानस्य कारणं किं तद् ज्ञातुमेव शिक्षकः प्रयत्नं करोति। अग्रिमः प्रश्नः, समाजे अध्यापकस्य स्थितिः कीदृशी भवेत्? समाजे शिक्षकस्य स्थितिः कीदृशी भवेत्? सामान्यजनवत्, प्रशासकवत्, आदर्शपुरुषवत्, नेतृत्ववत्? समाजे अध्यापकस्य स्थितिः कीदृशी भवेत्? समाजे शिक्षकस्य स्थितिः आदर्शपुरुषवत् भवेत्। यतोहि शिक्षकाणाम् एव अनुकरणं सर्वे कुर्वन्ति, सर्वत्र शिक्षकाणाम् एव सम्मानः भवति। यदि शिक्षकः यदि चरित्रवान् भवति तर्हि तस्य सम्मानः कुत्रापि न भवति। भवन्तः अन्य सर्वकारीय जनाः सन्ति, अर्थात् उद्योगं कुर्वन्ति, तान् पश्यन्तु, शिक्षकस्य सम्मानं पश्यन्तु। शिक्षकः किञ्चित् न्यूनं धनम् अपि प्राप्नोति, तथापि समाजे तस्य सम्मानम् अधिकम् अस्ति। समाजे तं जनः अधिकं सम्मानं प्रयच्छन्ति, कारणं सः आदर्शवान् अस्ति। अन्ये तथैव किञ्चित् आदर्शवान् न सन्ति। अग्रिमः प्रश्नः अस्ति, अध्यापकस्य वास्तविककार्यं किं स्यात्? यः अध्यापकः अस्ति तस्य मुख्यं कार्यं किं भवेत्? परीक्षासु छात्राणाम् उत्तराणां मूल्याङ्कनं सम्यक् रूपेण कुर्यात्, शिक्षकाणाम् अङ्कहरणं, पुनश्च छात्राणाम् अनुशासनहीनतायाः नियन्त्रणं, अत्रापि त्रुटयः सन्ति एव, टङ्कणत्रुटयः, छात्रगतप्रतिभायाः यथासाध्यं विकाससम्पादनम्। अत्र समुचितं विकल्पं भवति, अन्तिमविकल्पः एव। छात्राणां प्रतिभायाः विकासनम् एव शिक्षकस्य लक्ष्यं भवति। छात्राः कथं विकासं करिष्यन्ति, तेषां विकासः कथं भविष्यति, तदर्थमेव सः शिक्षकः प्रयासं करोति। शिक्षकेन प्रत्येकछात्रेण सह कथं व्यवहर्तव्यं, समत्वेन, व्यक्तित्वेन, मित्रवत् सम्बन्धः न स्थापनीयः। शिक्षकः प्रति छात्रभिः सह कथं व्यवहारं करणीयः? अत्यन्त सरलः प्रश्नः अस्ति। सर्वदा शिक्षकः छात्रैः सह मित्रवत् यदि व्यवहारं करोति, तत्र छात्रः अपि शङ्कान् अपि पृच्छति। मित्रमिति ज्ञात्वा अपि सः प्रत्येकसमस्यायाः समाधानं पृच्छति। यदि सः तत्र समानरूपेण न पश्यति, किञ्चित् स्वस्य ईगो यदि दर्शयति, तदा छात्रः किञ्चित् भयभीतः भवति। अतः सर्वदा यः शिक्षकः अस्ति सः मित्रवत् एव व्यवहारः करणीयः अस्ति। अग्रिमः प्रश्नः अस्ति, भवतः मते शिक्षायाः कस्य क्षेत्रस्य समस्या सर्वत्र महत्त्वपूर्णा अस्ति? कस्मिन् क्षेत्रे अस्माकं शिक्षा अत्यन्त, अथवा कस्मिन् भागे शिक्षा यदि सम्यक् रूपेण न भवति, अथवा तस्मिन् क्षेत्रे यदि समस्याः सन्ति, तर्हि बहु समस्या भवितुम् अर्हति। प्राथमिकक्षेत्रस्य, उच्चशिक्षाक्षेत्रस्य, माध्यमिकशिक्षाक्षेत्रस्य, तकनीकीशिक्षाक्षेत्र। प्राथमिक अस्ति प्रारम्भ, अर्थात् प्रथमकक्षातः पञ्चमी इति वक्तुं शक्नुमः। माध्यमिक अस्ति, अत्र अस्ति माध्यमिक अस्ति, षष्ठी, सप्तमी, अष्टमी, पुनश्च उच्चशिक्षा अस्ति नवमी, दशमी, नवमीतः द्वादश इति वक्तुं शक्नुमः। तकनीकी अर्थात् टेक्नोलॉजी अर्थमपि किञ्चित् सामान्यरूपेण जानीमः। टेक्नोलॉजी अस्ति, अर्थात् कस्मिन् क्षेत्रे यदि शिक्षा सम्यक् न भवति तर्हि समस्या अधिकाः भवन्ति। अत्र सम्यक् उत्तरमस्ति प्रथमविकल्पः एव। प्राथमिकशिक्षा यदि अस्माकं सम्यक् नास्ति तर्हि छात्राणां प्रगतिः कदापि भवितुं न अर्हति। भवन्तः अपि द्रष्टुम् अर्हन्ति, येषां शिक्षा प्रारम्भिककाले एव सम्यक् नासीत्, ते इदानीम् अपि सम्यक् रूपेण न पठन्ति। अतः प्राथमिकशिक्षा अवश्यं सम्यक् भवेत् एव। शिक्षा अनिवार्या भवति सर्वाङ्गीणविकासाय, राष्ट्रप्रगति, संस्कृति उत्थानाय, एतेभ्यः सर्वः। शिक्षा अनिवार्या किमर्थमस्ति? छात्राणां सर्वाङ्गीणविकासाय अस्ति, राष्ट्रप्रगतिनिमित्तमपि शिक्षा अति आवश्यकी अस्ति, अस्माकं संस्कृतेः अपि उत्थानाय अपि शिक्षा अत्यन्त अनिवार्या अस्ति। अतः अत्र सम्यक् विकल्पः भवति एतेभ्यः सर्वः एव। अग्रिमः विकल्पः अस्ति प्रश्नः, का आपस्तु बुद्धिदात्री? आपस्तु अर्थात् समस्याकाले, का समस्याकाले बुद्धिं प्रदानं करोति? विलासस्य, समुचितशिक्षा, मित्रमण्डली, एतासु न कापि। उत्तरं दातुं शक्नुवन्ति एव। का आपस्तु अर्थात् विपदसमये, विपत्काले बुद्धिदात्री भवति। समुचितशिक्षा एव समस्याकाले एव अथवा आपत्सु काले बुद्धिदात्री भवति। प्रवासे किं मित्रमिति युधिष्ठिरयज्ञसंवादे अपि कश्चन प्रश्नः अस्ति।
प्रवासे कः मित्रं, प्रवासे ज्ञानमेव मित्रं भवति, विद्या एव मित्रं भवति। अग्रिमप्रश्नः, शिक्षायाः सर्व उत्कृष्टम् उद्देश्यं किम्? अस्माकं शिक्षायाः मुख्य उद्देश्यं किं भवेत्? धनोपार्जनम्, उपाधिलाभः, सुनागरिकनिर्माणं, व्यवसायनिष्ठावर्धनम्। अत्यन्तः सरलः प्रश्नः एव अस्ति, उत्तराणि भवन्तः दातुं शक्नुवन्ति। सुनागरिकनिर्माणम् एव अस्माकं शिक्षायाः सर्व उत्कृष्ट उद्देश्यं भवेत्। अग्रिमः प्रश्नः, बहु सरलः प्रश्नः अद्य सन्ति, श्वः किञ्चित् कठिनात्मकप्रश्नाः भविष्यन्ति। एवं 5 अथवा 6 सेट् वयं प्रतिदिनम् अभ्यासं कुर्मः, तावत्तु लक्ष्यमस्ति एव। पुनश्च अग्रिमं प्रश्नं प्रति वयं गच्छामः इदानीम्। अग्रिमः प्रश्नः अस्ति, पाठ्यपुस्तके सर्वाधिकं मुख्यप्रकाराः सन्ति। पाठ्यपुस्तके सर्वाधिकं मुख्यप्रकाराः सन्ति श्रव्यं, दृश्यं, दृश्यश्रव्यम्, उपयुक्तेषु सर्वे। प्रश्नः अस्ति, अस्माकं पाठ्यपुस्तके सर्वाधिकं मुख्य के प्रकाराः सन्ति? श्रव्य अर्थात् श्रोतव्यः विषयाः सन्ति, अथवा दृश्य अर्थात् केवलं दृश्ययुक्तविषयाः सन्ति, अथवा दृश्यश्रव्यं वयं द्रष्टुं पारयामः, वयं श्रोतुमपि पारयामः, तादृशाः विषयाः सन्ति, अथवा उपयुक्तेषु सर्वे। अत्र समुचितं विकल्पं भवति उपयुक्तेषु सर्वे। पाठ्यपुस्तके अस्माकम् उपयुक्ते सर्वे सन्ति, यथा दृश्य उपकरणानि सन्ति, श्रव्य उपकरणानि सन्ति, दृश्य उपकरणानि सन्ति, दृश्यश्रव्य उपकरणानि सन्ति। पाठ्यपुस्तके इत्युक्ते तत्र सर्वं पाठ्य उपकरणानि अपि तत्र संलिखितानि भवन्ति, अतः उपयुक्तेषु सर्वे इति वयम् अत्र चयनं कर्तुं शक्नुमः। यदि विकल्परूपेण यदि उपयुक्तेषु सर्वे न भवति, तत्र केवलं सामान्यरूपेण दृश्य इति वक्तुं शक्नुमः। पाठ्यपुस्तकं दृश्य उपकरणानि इति वक्तुं शक्नुमः। पाठ्यपुस्तकम् इत्युक्ते केवलं पाठ्यपुस्तकेन सह उपकरणानि अपि तत्र बोधनं भवति। अग्रिमः प्रश्नः, निम्नलिखितेषु दृश्यम् उपकरणम् अस्ति। उपकरणसन्दर्भात् एव अस्ति। निम्नलिखितेषु कः वा किं दृश्य उपकरणं वर्तते? ग्रामोफोन्, चलच्चित्रं, टेप् रेकॉर्डर, फ्लैश कार्ड। अत्र वयम् उत्तरमपि दातुं शक्नुमः। ग्रामोफोन् ऑडियो उपकरणम् अस्ति, चलच्चित्रं वीडियो अस्ति, वीडियो एंड ऑडियो अस्ति, दृश्यश्रव्य उपकरणं, टेप् रेकॉर्डर केवलम् ऑडियो अस्ति, किन्तु फ्लैश कार्ड अस्ति, एतद् किम् अस्ति? केवलं विजुअल् अस्ति। विजुअल् अर्थात् केवलं द्रष्टव्यं। फ्लैश कार्ड इत्युक्ते कार्ड्बोर्ड् यत् भवति, यत् वयं दर्शयामः, पट्टचित्रं, केवल फोटोस् इति वक्तुं शक्नुमः। फ्लैश कार्ड अर्थात् केवल फोटोस् केवलं विजुअल् अस्ति, ऑडियो विजुअल् नास्ति एव। अतः अत्र सम्यक् उत्तरं भवति ऑप्शन् अन्तिमविकल्पः एव फ्लैश कार्ड इति। अग्रिमः प्रश्नः, शिक्षणे दृश्यसाधनानां सम्बन्धः भवति। अस्माकं शिक्षणे दृश्यसाधनार्थात् विजुअल् केन सह सम्पर्कितः भवति? शिक्षणेन सह अथवा विद्यालयेन सह, ज्ञानेन्द्रियेण सह, कोऽपि न। शिक्षणे दृश्यसाधनानां सम्पर्कः अस्ति। अत्यन्तः सरलः प्रश्नः एव, भवन्तः उत्तराणि अपि दातुम् अत्र शक्नुवन्ति। अस्माकं शिक्षणे दृश्यसाधनानां सम्पर्कः भवति शिक्षणेन सह। शिक्षणेन सह एव अस्माकं ये दृश्यसाधनानि सन्ति तेषां सम्पर्कः साक्षात् रूपेण भवति। प्रारम्भिकस्तरस्य छात्राः मुख्यरूपेण किं पठनम् इच्छन्ति वा किं पठितुम् इच्छन्ति? ये प्राथमिकस्तरस्य ये छात्राः सन्ति ते किं पठितुम् इच्छन्ति? किञ्चित् वयमपि चिन्तयामः, यदा वयमपि बालाः आसन् तदा वयं किं पठितुम् इच्छामः स्म? नाटकम् अथवा उपन्यासम् अथवा समाचारपत्रं, कथां। लघुबालाः तु नाटक उपन्यासमध्ये प्रभेदमपि न जानन्ति। समाचारपत्रं तु कदाचित् चित्राणि द्रष्टुम् इच्छन्ति, किन्तु तेषां मुख्यलक्ष्यं किं भवति? ते किं पठितुम् इच्छन्ति? कथां पठितुम् इच्छन्ति। प्रारम्भिकस्तरस्य छात्राः मुख्यरूपेण कथां पठितुम् इच्छन्ति, कथां श्रोतुम् इच्छन्ति। अतः तेषां कृते यानि पुस्तकानि सन्ति तत्रापि बालकथाः भवन्ति, वीरपुरुषाणां कथा भवति। अतः तेषां मुख्यम् इच्छा भवति कथां श्रोतुम् अथवा पठितुम्। अग्रिमः प्रश्नः अस्ति, संस्कृतभाषायां मूल्याङ्कनस्य महत्त्वम् अस्ति। संस्कृतभाषाक्षेत्रे मूल्याङ्कनस्य महत्त्वं किमर्थम् अस्ति? केवलं संस्कृतमिति न, भाषाशिक्षणं या कापि भाषा भवतु अथवा शिक्षणाय मूल्याङ्कनस्य महत्त्वं किमर्थम् इति अपि चिन्तयितुमपि शक्नुमः। छात्राणां प्रगतेः ज्ञानं, छात्राः कियत् प्रगतिः कृतवन्तः, तेषां प्रोग्रेस् कियत् अभवत् तद् ज्ञातुम्, उद्देश्यानां प्राप्तिसहायकः, यत्किमपि अस्माकम् उद्देश्यम् अस्ति तद् कथं स्थिरं भविष्यति अथवा तत् समाप्तं भविष्यति, उद्देश्यानां प्राप्तिनिमित्तं
अर्थात् अस्माकम् उद्देश्यं किं भवति, छात्रः ज्ञानवान् भवेत्, छात्रः निष्ठावान् भवेत्, एतत् सर्वम् अस्माकं लक्ष्यमस्ति। अतः उद्देश्यानां प्राप्तिनिमित्तम् अथवा व्यक्तिगतमार्गदर्शने सहायकः भवेत्, अर्थात् व्यक्तिगतरूपेण तस्य वयं सहायतां करिष्यामः, तदर्थम् अस्माकं वयं मूल्याङ्कनं कुर्मः। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये अपि अवश्यम् उपस्थापयन्तु। ए बि सि डि किं सम्यक् भवति, अथवा डि विकल्पे अस्ति सर्वे। अत्र सम्यक् उत्तरं भवति सर्वे डि एव भवति। अर्थात् मूल्याङ्कनं किमर्थं कुर्मः, छात्राणां प्रगति ज्ञातुं मूल्याङ्कनं कुर्मः, छात्राः कियत् पठितवन्तः, तस्य गतवर्ष अपेक्षया इदानीं कियत् तस्य ज्ञानवर्धनम् अभवत् इत्यादि ज्ञातुं वयं परीक्षां कुर्मः। पुनश्च उद्देश्यानां प्राप्तिनिमित्तमपि सहायकः भवति। अस्माकम् उद्देश्यं यथा आसीत् छात्रः 90% आनयतु अथवा पाठितविषयाः छात्रस्य स्मरणे भवतु, तदपि अस्माकम् उद्देश्यम् अस्ति। अतः उद्देश्यप्राप्तिनिमित्तमपि सहायकः भवति। अतः तदपि अस्माकम् एकं लक्ष्यमस्ति। पुनश्च व्यक्तिगतमार्गदर्शने यथा सः सहायकः भवति, तदर्थमपि अस्माकं लक्ष्यम् अस्ति। अतः अत्र सम्यक् विकल्पः भवति आप्शन् डी एव। अग्रिमः प्रश्नं प्रति गच्छामः। वर्तमानसमये संस्कृतपरीक्षाः आयोजिताः भवन्ति। वर्तमानसमये कीदृशाः संस्कृतपरीक्षाः आयोजिताः भवन्ति? वस्तुनिष्ठरूपे, मौखिकरूपे, निबन्धात्मकरूपे, सर्वे। सरलः प्रश्नः। वयं सर्वे अपि जानीमः, इदानीं ये केपि परीक्षां प्रयच्छन्ति संस्कृतक्षेत्रे भवतु अन्यक्षेत्रे भवतु, प्रायः सर्वे प्रश्नाः भवन्ति। वस्तुनिष्ठरूपे प्रश्नाः भवन्ति, मौखिक इण्टर्व्यू रूपेण परीक्षा भवति, निबन्धात्मकप्रश्नाः अपि आगच्छन्ति। अतः अत्र समुचितविकल्पः भवति सर्वे इति। विद्यालयस्तरे वस्तुनिष्ठपरीक्षा भवन्ति, निबन्धात्मकः भवति। पुनश्च केवलं यदि चयनपरीक्षाविषये चिन्तयामः, केवलं वस्तुनिष्ठपरीक्षा भवति। किन्तु उच्चस्तरे यथा लेक्चर्शिप् इण्टर्व्यू भवतु, लेक्चर्शिप् निमित्तं भवतु, अथवा VC कुलपतीनां नियुक्तिनिमित्तं भवतु, तस्मिन् क्षेत्रे मौखिकपरीक्षा भवति। अतः वक्तुं शक्नुमः अत्र प्रायः सर्वे परीक्षाः इदानीं संस्कृतशिक्षणक्षेत्रे चलन्ति इति। संस्कृतमिति न, अन्यक्षेत्रेषु अपि तथा चलन्ति। अग्रिमः प्रश्नः अस्ति, संस्कृतशिक्षणस्य प्रमुख उद्देश्यम् अस्ति। संस्कृतशिक्षणस्य अस्माकं मुख्यं लक्ष्यं किं? रक्षात्मकः भवेत्, अस्माकं छात्रः रक्षात्मकः भवेत्, ज्ञानात्मकः भवेत्, अथवा सृजनात्मकः भवेत्, उपयुक्तः सर्वे। समुचितम् उत्तरं सर्वे जानन्ति। अत्र समुचितविकल्पः भवति उपयुक्तः सर्वे। छात्रः यदि शिक्षाग्रहणं करोति, सेल्फ् डिफेन्स् अपि भवेत्, सः स्वस्य रक्षामपि कर्तुं समर्थः भवेत्, ज्ञानात्मकज्ञानी अपि भवेत्। यत् सः ज्ञानं ग्रहणं कृतवान् तत् सृजनात्मक अर्थात् लेखनद्वारा अपि प्रकाशयितुम् अपि समर्थः भवेत्। अतः अस्माकं लक्ष्यं सर्वत्र अस्ति, रक्षात्मकः भवेत्, ज्ञानात्मकः भवेत्, सृजनात्मकः भवेत्। अतः अत्र समुचितविकल्पः भवति डी इति। अत्र एतदेव, एते प्रश्नाः एव इदानीम् अद्यतन आसन् एव। आशा करोमि भवन्तः अपि सर्वे कुशलिनः सन्ति, पुनश्च सकुशलम् अत्र उत्तराणि अपि स्थापितवन्तः। कस्य कियत् अङ्कान् आसीत् कृपया कमेण्ट् बाक्स् मध्ये अपि लिखन्तु, येन वयं ज्ञातुं पारयामः अस्माकं प्रश्नपत्रं कथम् आसीत् इत्यादि विषये। तावत्पर्यन्तं विरमामि, पुनः अद्य मिलामः इतोपि एकं नूतनं विषयं स्वीकृत्य। परीक्षापर्यन्तं प्रतिदिनं घण्टाद्वयम् अथवा त्रयं वयम् अत्र चर्चां कुर्मः। धन्यवादः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्।